अनुष्टुप् छन्दः माता शत्रुपिता वैरी येन बालो न पाठितः न शोभते सभामध्ये हंसमध्ये बको यथा विद्या ददाति विनयम् विनयादयाति पात्रताम् पात्रत्वात् धनमाप्नोति धनधर्मं ततः सुखम् सूर्यश्चन्द्रो गणो वृक्षो नदीधेनुश्च सज्जनः एते परोपकाराय विधात्रैव विनिर्मिता अद्वेदगात्राणि शुध्यन्ते मनसत्येन शुध्यते विद्या तपोभ्यां भूतात्मा बुद्धिर्ज्ञानेन शुध्यते धृतिक्षमादमोऽस्तेयं शौचमिन्द्रियनिग्रहः निर्विद्या सत्यमक्रोधो दशकं धर्मं लभते।